For advertisement, call 8125893028. Our Gmail maxtvtelugu@gmail.com. महाज्वालाय धीमहि तन्नक्षत्र प्रचोदयात्। गोविन्द ओम वैश्वानरमहे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात्। अग्निं प्रतिष्ठाप्य अग्निविद्धाग्निं प्रज्वाल्य प्राक्तोयं निधाय। बात अणिंजिरकूडदु अणिंजिरुत्ता कण तेरियல எனக்கு கற்பூரம் போடுங்க आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिनन्द्यदास्ते स्वाहा। धाता पुरस्ताद्यमुदा जगार चक्रप्रविद्वान् प्रतिशश्चतस्तः तमेवं विद्वान् अमृतिः भवति नान्यः पन्था अयनाय विद्यते स्वाहा। यज्ञेन यज्ञमेजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनागं महिमानस्यन्ते यत्र पूर्वे साध्याः सन्ति देवाः स्वाहा। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्
प्रचोदयात् स्वाहा ओम नारायणाय विद्महे वासुदेवाय धीमहि ओम नारायणाय विद्महे वासुदेवाय धीमहि नो विष्णु प्रचोदयात् स्वाहा सर्वाविनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे स्वाहा ओम नमो भगवते वासुदेवाय धन्वन्तरये अमृतस्थाय सर्वाविनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे स्वाहा धन्वन्तरे महाविष्णव इदन्न मम ओम पांचजन्याय विद्महे पावमानाय धीमहि तन्नो शंकर प्रचोदयात् स्वाहा अव्यवाभिमादिशाकं रक्षोणं मृदाजिष्णुं मणि निष्मन्तं देत्यदं बुरन्दिं विघ्नेगस्विष्टकृतबाहुवेम स्विष्टमग्ने अभिदत्तनाहि विश्वादेवा प्रसना अभिष्या उर्नपन्ताः प्रसन्विवाहि ज्योतिष्मध्ये शजरण् आयु स्वाहा अग्नये स्विष्टकृते दन्नभमाय ये एतत्कर्मसमृद्ध्यर्थं जयादिष्टानविन्दादि होमं करिष्ये जन्म आत्मनः विन्दाभूत अग्निष्ठत् पुनरागाः जातवेदा विचर्षणि स्वाहा अग्नेदन्नमम यत्पागत्रामनसा धीनदक्षाणि यज्ञस्य मन्वदे मर्तासः अग्निष्ठद्धोता ऋद्विजान्निष्ठो देवान् अग्नेदन्नमम भूस्वाहा अग्नेदन्नमम भुवस्वाहा वायुवे सुवस्वाहा सूर्यायदन्नमम ओम भूर्स्वस्वाहा प्रजापतेदन् कर्मषाट्गुण्यार्थं केशवादि होमं करिष्ये केशवाय स्वाहा స్వామివారి కైంకర్యంలో ఉండండి. అన్ని గుళ్ళు కాదు, మనం మన చేతి వల్ల ప్రతిష్ఠ అయిన గుడికి మనం చేయకుండా ఆపేస్తే దాని దోషం తగ్గుతుంది. ఒకటి మేము చెప్తాం అందరికీ, గుళ్ళు కడుతున్నామంటే సార్ గుడికి అర్చకుడు మీరు దాని లైఫ్ టైం మీరు పాలిస్తారు అన్న నమ్మకం ఉంటే మాత్రమే గుడి కట్టండి, లేకపోతే దానికి దగ్గర కూడా పోకండి. పిల్లల్ని పెంచడం అయినా సరిగ్గా పెంచకపోతే ఏమవుతారు, ప్రౌఢీలు అవుతారు అన్నట్టు దేవుడిని సరిగ్గా పట్టించకపోతే ఆ దోషం మనకే తగ్గుతుంది. ఎవరెవరు మీరంతా ఉండి ఆ ఫ్యామిలీ వాళ్ళందరూ ఉండి స్వామివారి కైంకర్యం ముందు ముందు బాగా చేసుకుంటూ వెళ్ళాలి. అందరూ ఫ్యామిలీలు బాగుండాలి. निवेदयामि प्राणग्रहण स्वाहा प्राणग्रहण स्वाहा व्यानग्रहण स्वाहा उदानग्रहण स्वाहा समानग्रहण स्वाहा ब्रह्मणे स्वाहा अमृत अमृत अमृतावस्था नमसि अमृता पिता नमसि मध्ये मध्ये पाणिपयामि उद्दीप्यस्य जातवेदो वघ्नन्निर्दिं मम पशुगुश्चवक्यमावह जीवनं च दिशो दिशा मानो युंषे जानवे रोगामश्वं पुरुषं जगत् अभिप्रदग्न आगहिष्यामा वैपादय प्रत्यक्षदेवं सन्दर्शयामि शुभगुं शुभौ ओम श्रीं श्रीयै नमः ओम अमुदोद्भवायै नमः ओम कमलायै नमः ओम चन्द्रसहोदर्यै नमः ओम विष्णुपत्न्यै नमः ओम वैष्णव्यै नमः ओम वरारोहाय नमः ओम हरिवल्लभायै नमः ओम चार्ङ्गिन्यै नमः ओम देवदेविकायै नमः ओम सुरसुन्दर्यै नमः ओम महालक्ष्मी नमः सर्वोभीष्टबलप्रद अष्ट ऐश्वर्य साम्राज्य मङ्गलमाङ्गल्य महालक्ष्म्यै नमो नमः च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्थकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रिया तेन देवा अयजन्ता साध्याशयश्च ये तस्मात् कारिन्द्रश्च
प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् सत्रबुद्धविष्टयन्तुष्टबौधस्सुभिदमुग्रवीरमो इन्द्रस्तोमेन पञ्चमिदं वादेन सकलेन रक्षा इन्द्रस्तोमेन पञ्चमिदं वादे मध्यमेन सकलेन रक्षा सत्रबुद्धविष्टयन्तुष्टबौधस्सुभिदमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सहरेण रक्षा रक्षा ட்ரை பண்ணா அவன் அவுட் ஆகலன்னா அடிச்சிருப்பான் ஜடேஜா நான் எதிர்பார்த்தேன் அப்படி சொல்ல முடியாது நான் நேற்று मधुक्षरन्ति सिन्धवः माध्वीर्न सन्तोषधीः मधुनक्तमुषोषसि मधुनत्पात्तिवकुम्भजः मधुद्यौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागुमस्तु सूर्यः ऋषिबन्धवे अच्युता गोत्र ब्रह्मणेव राजा श्री अपूर्व जामदज्ञ पंचाविषय प्रवरान्वित श्रीवत्स गोत्रोद्भवी रक्तानगमन क्षीराब्धि शर्मण पुत्री आकाश शर्मण पुत्री Vitambo, Diva, Dagana Puchavya, Vayunan Makale,